मूर्जे महादन मयूरनाय शिक्षते योगशिमरतस्सवाजदीनः वशतेर्वं तस्मादु अरुङ्गमावो य शिक्षाय स्नानार्धे अक्षतलेयंडि वस्त्रयज्ञार्धे अक्षतां समर्पयामि अभिवस्त्रा सुसनान्येन शापि सुदुगा पूजमानः अभिचन्द्रावर्तिरण्यवष्पा नदीनो देव स्वस्त्रयज्ञार्धे अक्षतां समर्पयामि मल्लक्षतलेयंडि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्या यस्सायनं पुरस्तादु आयुष्यमग्निं पदमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तेजः यज्ञविदार्धे अक्षतां समर्पयामि पस्वं कलुवडेयंडि परिग्रहितमयानिष्टं देवी कल्याणदायिनी सौभाग्यवस्तनित्यं गृहात्मं हरिवल्लभ कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं मया नित्यं महादेव दुब्बं दास्यामि सुन्दर आयने दे परायने दुर्वारुहन्तु पुष्पिनी भद्राक्षपण्डरीकानि समुद्रस्य ग्रहाय मे पुष्पं पूजयामि शुमुखाय नमः మొత్తం అయిపోయినంత వరకు పెడుతున్నాండి शुमकाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः ईरम्बाय नमः स्कन्दपूर्वजाय नमः स्कन्दाग्रजाय नमः सर्वसिद्धे प्रदायकाय नमः सर्वकार्यक्रीदा पूजिताय नमः महागणाधिपतये नमः ఒకటి పెట్టి దండం పెట్టుకోండి महागणाधिपतये नमः षोडशनाम पुष्पं पूजयामि नानाविधवनोर पुष्पाणि पूजयामि वनस्पतोर्भवै दिव्यैर्नानागन्धे सुषमितमाग्रे सर्वदेवानां धूपोयां प्रतिः यदा धूपमाग्रापयामि दीपं दर्शयामि वेदादिवर्णसम्भूतं नादरूप निरामयन्निललण्डि अज्ञानतिमिरस्करं घण्टानादं श्रावयामि ओम नैवेद्यं पुरोक्षापरिषिञ्च अमृतमस्तु अमृतो विधानमसि कंडशक्करकज्जूरादि नारिकेलसमन्वितम् आहारं भक्षभोजञ्च नैवेद्यं प्रतिहीदां स्वीकरणि प्राणापान उदान समान ब्रह्मण्ये स्वाहा नैवेद्यं समर्पयामि ताम्बूलार्धे ताम्बूलं स्वामी ఎంతో అంత దక్షిణ పెట్టు दिव्यमंगल निराजनम् अवधारयामि नीराजनं नमस्करोमि सप्तमे उरावन्तु यत्र वीरावरसा वाचमक्रदा तत्र सगाय सज्ञानदे भद्रेशां लक्ष्मी ईजादिवासी महाकाली महालक्ष्मी महासरस्वरूपिणी सरलवैसं श्रीमन्महा गणाधिपति देवताय नमः दिव्यमंगल निराजनम् अवधारयामि हिरण्यपात्रं मधु पूर्णं ददाति मदव्योसानि देकदा ब्रह्मनुपहारति एकदैवयमानेनायुस्ते ददाति साम्राज्यं भोजनं स्वाराज्यं పారమేష్టుకం రాజన్ దేవల విఘ్నేశ్వర మహారాజుకే దండం పెట్టుకుని నమస్కారం చేసుకోండి సమయం శ్రీ శ్రీమాత్రే నమః నమస్కారం చేసుకోండి నమస్కారం చేసుకొని పాపను బాబుని వదిలిపెట్టండి ఫలితం ఏమో అంతే కదా కానిస్టేబుల్ అన్నప్రసన్న చేస్తే పంతులు చేస్తే అట్లా ఉండాలి మరి